शरत्थविः सप्तास्याहन्वरिभयः त्रिसप्त समितः कृता वर्तता पथ्यां भूमिर्पितश्रोत्रादो तथा लोकागो अकल्पयन्नम् वेदाहमेतं वरुणं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा भवदमयदास्ते ध्याता परस्तास्यमुदाजहार चक्रप्रविद्वान् मृदशश्चतस्रः तमेवं विद्वानमृतयः भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् तेह नागं महिमानः सजन्ते तत्र पूर्वे साध्याः सन्ति देवाः अद्भस्सम्भूतः पृथिव्यैरथा विश्वकर्मण समवर्तताधि तस्य त्वष्टावदधत्रोपमेधि तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतु श्रेष्ठते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनिषाण अमं मनिषाण सर्वं मनिषाण भरणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह ताम् आपह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयङ्गामश्वन्दुरुषानहम् अश्वपूर्वां प्रथमद्यां हस्तिनाभप्रबोधिनीं श्रियं देवीमपह्वये श्रीर्मा देवे च सदां तां संस्कृतां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहावह्वये श्रियम् चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा न दन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतुमां देवसदः कीर्तिश्च मनिना सह प्रातर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे कृत्तिपासामलां ज्येष्ठां लक्ष्मीर्नाशयाम्यहम् अभूतमसमर्थं च सर्वान् निर्णुद मे गृहात् गन्धद्वारान्तराधरुषां नित्यपुष्टाङ्गरीषणीम् ईश्वरी गो सर्वभूतानां तामिहावह्वये श्रियम् मनसः काममाकोतिं वाचः सत्यमशीमहि शूनागोरूपमन्नस्य महिश्रेयश्रयतां यशः कर्दमेन प्रजाभूता महि सम्भवकर्तमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपस्सृणन्तस्निग्धानि चक्रे तव समे गुहे च देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गळां पद्ममालिनीम् चन्द्राश्वान् विन्देयं पुरुषानहं यस्य च प्रयतो भूत्वा जुहुयादाज्यमन्वहं श्रियः पञ्चदशर्चं च श्रीकामस्य च चन्दवेद आनन्दः कर्तमवार्थसाधके शरण्ये त्र्यम्बके गौरिनारायणि नमोऽस्तु ते।